व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्द गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्द गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्द गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्द गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः
भूतावासो गिरावास श्रीनिवास श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः
श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियश्रान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियश्रान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियश्रान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियश्रान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमः चोळपुत्र प्रियश्रान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो
व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्व्यङ्कटनायकः
सर्वदेवैक शरणं सर्वदेवैकदैवतं समस्तदेव कवचं सर्वदेव शिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियापतिः अच्युतानन्द गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैक शरणं सर्वदेवैकदैवतं समस्तदेव कवचं सर्वदेव शिखामणिः व्यङ्कटेशो वासुदेवो प्रद्युम्नामितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशव गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियापतिः अच्युतानन्द गोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैक शरणं सर्वदेवैकदैवतं समस्तदेव कवचं सर्वदेव शिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकालेय पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्त्वत् प्राप्नोत्य संशय ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदम् विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वेश्वर्यप्रदन्नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्व्यङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन व्यङ्कटेशसमो देवो न भूतो न भविष्यति इति ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीव्यङ्कटेशस्तोत्रं सम्पूर्णम्।